गुरुभ्यो नमः। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम्। वयमिदानीं मीमांसा न्यायप्रकाशे विधिविचारं कुर्वन्तः स्मः। ग्रन्थस्य पंक्तिः इत्थं भवति। यत्र तु कर्म प्रकारान्तरेण प्राप्तं तत्र तदुद्देशेन गुणमात्रविधानं यथा दध्ना जुहुयात् इत्यत्र होमस्य अग्निहोत्रं जुहुयात् इत्यनेन प्राप्तत्वात् होमोद्देशेन दधिमात्रविधानं दध्ना होमं भावयेत् इति। यत्र तु उभयम् अप्राप्तं तत्र विशिष्टं विधत्ते तदुक्तं न चेत् अन्येन शिष्टाः इति। शिष्टाः उपदिष्टाः इत्यर्थः। यथा सोमेन यजेत इत्यत्र सोमयागयोः अप्राप्तत्वात् सोमविशिष्टयागविधानं सोमवता यागेन इष्टं भावयेत् इति। न च उभयविधाने वाक्यभेदः विशिष्टस्य एकत्वात्। विशिष्टविधौ च मत्वर्थलक्षणा सोमपदेन मत्वर्थः लक्ष्यते सोमवता इति। न हि मत्वर्थलक्षणां विना सोमस्य अन्वयः संभवति। यदि तावत् सोमयागयोः ऐकरूपेण भावनायां करणत्वेन एव अन्वयः सोमेन यागेन इष्टं भावयेत् इति ततः उभयविधाने वाक्यभेदः। सोमस्य यागवत् फलभावनाकरणत्वेन प्राधान्यापातश्च यागार्थत्वानुपपत्तिश्च यागे द्रव्यानुपपत्तिश्च प्रत्ययवाच्य भावनायाः समानपदोपात्तेन यागेन करणाकांक्षा निवृत्तत्वेन भिन्नपदोपात्तस्य सोमस्य करणत्वेन अन्वयानुपपत्तिश्च स्यात् इति ग्रन्थस्य पंक्तिः। सर्वादौ विवरणं पश्यामः। विधिः अप्राप्तार्थविधायकः अज्ञातार्थविधायकः प्रयोजनवदर्थविधायकः भवति। विधेः उदाहरणं दत्तम् अग्निहोत्रं जुहुयात् स्वर्गकामः इति। स्वर्गरूप फलवान् भवति अयं धात्वर्थः होमः। होमस्य नाम अग्निहोत्रमिति। इदञ्च अग्निहोत्रम् अज्ञातं भवति। एवं अज्ञातस्य अग्निहोत्र होमस्य विधायकः भवति विधिः। विधेः द्वितीयः प्रकारः भवति दध्ना जुहुयात् इत्यत्र। होमः अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यनेन वाक्येन प्राप्तः। अतः विधिः प्राप्तस्य होमस्य विधानं न करोति अपि तु दध्नः विधानं करोति। यतः दधि अप्राप्तमस्ति दध्नः विधानं विधिः करोति। अत्र तिङ् प्रत्ययस्य अर्थः भावना भावयेत् इति बोधः। जुहुयात् इत्यत्र हू धातुः हू धात्वर्थः होमः। होमः प्राप्तः अस्ति अतः साध्यत्वेन अन्वयः। होमं भावयेत् इति दधि अप्राप्तमस्ति दध्नः साधनत्वेन अन्वयः। तथा च दध्ना होमं भावयेत् इति शाब्दबोधो भवति। एवं गुणविधेः उदाहरणं भवति दध्ना जुहुयात् इति। दधि गुणः। गुणः नाम मीमांसायाम् अङ्गम् इत्यर्थः। दध्यादेः गुणस्य विधायकः विधिः गुणविधिः। दधिरूपस्य गुणस्य विधानं करोति इत्यतः दध्ना जुहुयात् इति गुणविधिः। अस्य गुणविधेः दध्ना होमं भावयेत् इति शाब्दबोधः। विशिष्टविधेः उदाहरणं दीयते। सोमेन यजेत इति। सोमवता यागेन इष्टं भावयेत् इति शाब्दबोधः भवति। सोमेन यजेत इत्यत्र सोमस्यापि विधानं क्रियते यागस्यापि विधानं क्रियते परन्तु पार्थक्येन विधानं न क्रियते। सोम विशिष्ट यागस्य विधानं क्रियते। एवं तत्प्रत्ययस्य अर्थः भावना
भावयेत् इति बोधः कस्यचित् इष्टस्य साध्यत्वेन अन्वयः, अतः इष्टं भावयेत् इति अन्वयः। धात्वर्थः यागः, यागस्य अप्राप्तत्वात् साधनत्वेन अन्वयः, यागेन इष्टं भावयेत् इति अन्वयः। सोमस्यापि विधानं कर्तव्यं, परन्तु पार्थक्येन विधातुं न शक्यते इत्यतः यागे सोमस्य वैशिष्ट्यं सम्पाद्यते, सोमवैशिष्ट्यं यागे सम्पाद्यते। एवञ्च सोमवान् यागः इति अन्वयः भवति, यागस्य साधनत्वेन अन्वयः, अतः सोमवता यागेन इष्टं भावयेत् इति शाब्दबोधः। सोमवता यागेन इष्टं भावयेत् इत्यत्र मत्वर्थलक्षणा स्वीकर्तव्या भवति। सोमवैशिष्ट्यं यागे सम्पादनार्थं मत्वर्थः लक्षणीयः भवति। मतुप्रत्ययस्य यः अर्थः सः लक्षणया वक्तव्यः। यतः वेदे तु सोमेन यजेत इत्येव प्रयोगः दृश्यते, तदस्य अस्मिन् अस्ति इति मतुप्। एवं मतुप्रत्ययः तत्र वेदे न दृश्यते, अतः मतुप्रत्ययस्य यः अर्थः सः लक्षणीयो भवति, तेन च सोमवान् यागः इति रूपं निष्पद्यते। मत्वर्थलक्षणां विनापि वाक्यार्थः सम्भवति खलु, कुतः लक्षणा स्वीक्रियते? यदि शक्यार्थः उपपद्यते तर्हि लक्षणास्वीकारः अन्यायाय भवति। कुतः लक्षणा स्वीक्रियते इति प्रश्नः क्रियते। कथम् अन्वयः इत्युक्ते समानाधिकरणेन अन्वयो भवतु। समानविभक्तिकयोः समानाधिकरण्यम् इति नियमः। एवं सोमेन यागेन इति अन्वयः कर्तव्यः। अत्र समानविभक्तिः भवति, तृतीया विभक्तिः। सोमेन इत्यत्रापि तृतीया, यागेन इत्यत्रापि तृतीया। एवं समानाधिकरण्येन एकेनैव रूपेण अन्वयो भवतु, तेन च मत्वर्थलक्षणा नापेक्षिता इति कश्चन पक्षः, पूर्वपक्षः। एवम् एकरूपेण अन्वयो भवतु इति कश्चन पूर्वपक्षः। एवं स्वीक्रियमाणेपि पञ्चदोषाः भवन्ति इति ग्रन्थे निरूपणं क्रियते। सम्प्रति ग्रन्थस्य पङ्क्तिं पश्यामः। यत्र तु कर्म प्रकारान्तरेण प्राप्तं तत्र तदुद्देशेन गुणमात्रविधानम् इति पङ्क्ति। पूर्वम् उदाहरणं दत्तम्, अग्निहोत्रं जुहुयात् स्वर्गकामः इति। अत्र कर्म न प्राप्तम्, अतः कर्मणः विधानं क्रियते। एवम् अग्रिम उदाहरणे अर्थात् दद्ना जुहुयात् इत्यत्र कर्म प्रकारान्तरेण प्राप्तम्, अग्निहोत्रं जुहोति अथवा अग्निहोत्रं जुहुयात् स्वर्गकामः इति विधिना अग्निहोत्ररूपं कर्म प्राप्तमस्ति। अन्यः प्रकारः प्रकारान्तरं, तेन प्रकारान्तरेण अर्थात् अन्येन प्रमाणेन, अन्येन वेदवाक्येन कर्म प्राप्तमस्ति, कर्म ज्ञातमस्ति। अतः तत्र तस्मिन् सन्दर्भे तदुद्देशेन कर्म उद्दिश्य कर्मोद्देशेन गुणमात्रविधानं। गुणः नाम अङ्गम् इत्यर्थः, अर्थात् द्रव्यम् अथवा देवता। प्रकृते द्रव्यं स्वीक्रियते। एवं गुणमात्रविधानं, केवलं दद्नः विधानं, दधि द्रव्यस्य विधानम्। अग्निहोत्र होम प्रापकः विधिः भवति अग्निहोत्रं जुहुयात् इति। एवं अग्निहोत्रं जुहुयात् इति वेदवाक्येन अथवा विधिवाक्येन होमः प्राप्तः अस्ति, ज्ञातः अस्ति। अतः प्राप्त होमोद्देशेन दधिमात्रविधानं, गुणमात्रविधानं, केवलं दद्नः विधानं क्रियते। दद्ना जुहोति इत्यत्र दद्नः अप्राप्तत्वात् दद्धि विधीयते। एवञ्च दध्ना होमं भावयेत् इति शाब्दबोधः भवति। अग्रे विशिष्टविधेः निरूपणं क्रियते। यत्र तु उभयम् अप्राप्तं तत्र विशिष्टं विधत्ते। उभयम् अर्थात् यत्र धात्वर्थः अज्ञातः, गुणोऽपि अज्ञातः, तत्र गुणस्यापि विधानं क्रियते,
धात्वर्थस्यापि विधानं क्रियते इति। यत्र उभयम् अप्राप्तं गुणाः कर्म इति उभयं यत्र अज्ञातं तत्र तस्मिन् वाक्ये विशिष्टं विधत्ते, विशिष्टस्य विधानं क्रियते। एवञ्च अप्राप्तार्थज्ञापकः विधिः भवति, अज्ञातार्थज्ञापकः विधिः भवति। कति वा अंशाः भवन्तु, अज्ञातः अंशश्चेत् तस्य विधानं क्रियते। अयं विचारः सूत्रे उक्तः, तदुक्तं न चेदन्येन शिष्टाः इति। अनेन सूत्रेण एतन्निरूपितमस्ति। सूत्रे शिष्टाः इति पदमस्ति। तस्य कः अर्थः इत्युक्ते शिष्टाः उपदिष्टाः इत्यर्थः। शिष्टपदस्य उपदिष्टः इत्यर्थः। अन्येन उपदिष्टः न चेत्, अन्येन प्रमाणेन अन्येन वाक्येन उपदिष्टः न चेत् तस्य विधानं क्रियते। अर्थात् प्रमाणान्तरेण यत्र प्राप्तिर्न भवति तत्र अप्राप्तस्य सर्वस्यापि पदार्थस्य विधानं क्रियते इति अर्थः। उदाहरणं दीयते यथा इति। सोमेन यजेत इत्यत्र सोमयागयोः अप्राप्तत्वात् सोमविशिष्टयागविधानम्। विशिष्टविधेः उदाहरणं भवति सोमेन यजेत इति। तत्प्रत्ययस्य अर्थः भावना, अर्थात् शब्दभावना। शब्दभावना विधानं करोति। अनेन वाक्येन पदार्थद्वयम् उपदिष्टम्। एकः धात्वर्थः यागः, अपरः गुणः सोमः। एवं सोमोऽपि अप्राप्तः, धात्वर्थः यागोऽपि अप्राप्तः। तदेव उक्तं सोमयागयोः अप्राप्तत्वात्, सोमस्य यागस्य च अप्राप्तत्वात् अज्ञातत्वात् सोमविशिष्टयागविधानं, सोमसहितयागविधानं क्रियते। सोमविशिष्टस्य यागस्य विधानं क्रियते, सोमसहितस्य यागस्य विधानं क्रियते। तर्हि कः शाब्दबोधः इत्युक्ते सोमवैशिष्ट्यं यागे सम्पादनीयं, सोमवान् यागः इति। तदर्थं मत्वर्थलक्षणा अपेक्षिता भवति। तत्प्रत्ययस्य अर्थः भावना, भावयेत् इति बोधः। धात्वर्थः यागः, यागः अप्राप्तः, यागेन भावयेत् इति वक्तव्यम्। अस्मिन् वाक्ये फलं किमपि न निर्दिष्टम्। अतः इष्टसामान्यस्य साध्यत्वेन अन्वयः। एवञ्च इष्टं भावयेत् इति। केन इत्युक्ते धात्वर्थः अप्राप्तः, धात्वर्थः साधनं भवति, यागेन इष्टं भावयेत् इति भवति। सोमस्य यागे वैशिष्ट्यमस्ति, अतः सोमवता यागेन इष्टं भावयेत् इति शाब्दबोधः भवति। एवञ्च सोमविशिष्टः यागः विधीयते इति ज्ञातं। न च उभयविधाने वाक्यभेदः। तदुपरि प्रश्नः भवति, सोमस्यापि विधानम् अनेन एकेन वाक्येन क्रियते, तेनैव वाक्येन यागस्यापि विधानं क्रियते। प्रकृते एकः एव विधिः, एकः विधिः पदार्थद्वयं विधत्ते। एवम् उभयविधाने वाक्यभेदः भवति खलु, वाक्यं भिद्यते खलु। सोमेन भावयेत्, यागेन भावयेत् इति वाक्यभेदः सम्भवति खलु इत्युक्ते न च, वाक्यभेदः न भवति। कुतः न भवति इत्युक्ते प्रकृते विशिष्टस्य विधानं क्रियमाणमस्ति। विशिष्टम् इत्युक्तेपि पदार्थद्वयमस्ति खलु इत्युक्ते नास्ति। विशिष्टस्य एकत्वात् विशिष्टः पदार्थः एकः एव भवति। सः कः पदार्थः इत्युक्ते यागरूपः पदार्थः।
यागरूपः पदार्थः एव विधीयते, परन्तु सोमविशिष्टः सः यागः शुद्धः नास्ति, अपि तु सोमविशिष्टः यागः। एवं च सोमविशिष्टस्य यागस्य एकत्वात् तस्य एकस्यैव पदार्थस्य यागरूपस्य विधानात् वाक्यभेदः नास्ति। अग्रे निरूपणं क्रियते विशिष्टविधिः कथं क्रियते इति। विशिष्टविधौ च मत्वर्थलक्षणा। सोमवैशिष्ट्यं यागे सम्पादनीयमस्ति। वेदे तु सोमवान् इति न निर्दिष्टम्, अतः मत्वर्थलक्षणा स्वीकर्तव्या भवति। लक्षणया मतु प्रत्ययस्य अर्थः वक्तव्यो अस्ति। एवं सोमवान् यागः इति सोमवैशिष्ट्यं यागे सम्पाद्यते। एवञ्च विशिष्टविधौ मत्वर्थलक्षणा अपेक्षिता अस्ति। मत्वर्थः कुत्र लक्ष्यते इत्युक्ते सोमपदेन मत्वर्थः लक्ष्यते। सोमेन इति पदमस्ति, तस्मिन् सोमपदे मत्वर्थः लक्ष्यते। एवञ्च तृतीया विभक्तौ सोमवता इति भवति। प्रथमा विभक्तौ सोमवान् इत्यर्थः। अग्रे निरूपणं क्रियते न हि मत्वर्थलक्षणां विना सोमस्य अन्वयः सम्भवति। सिद्धान्तिना लक्षणा स्वीकृता। लक्षणा दोषाय भवति खलु, लक्षणां विना अन्वयः उपपद्यते खलु इति पूर्वपक्षिणाम् आशयः। मत्वर्थलक्षणां विना सोमस्य अन्वयः न भवति इति सिद्धान्तिभिः उच्यते। लक्षणां विना यदि अन्वयः कर्तव्यः तर्हि कथं कर्तव्यः इत्युक्ते गुणस्य, उपपदार्थस्य, धात्वर्थस्य, यागस्य च एकेनैव रूपेण अन्वयः कर्तव्यः। एकरूपं नाम समाना विभक्तिः। तर्हि कथम् इत्युक्ते सोमेन यागेन इति अन्वयः क्रियताम्। तेन च मत्वर्थलक्षणायाः अपेक्षा नास्ति खलु इति प्रश्नः। यदि तावत् सोमयागयोः ऐकरूपेण भावनायां करणत्वेनैव अन्वयः, साधनत्वेनैव भावनायाम् अन्वयो भवतु। यथा धात्वर्थस्य साधनत्वेन अन्वयः, तद्वदेव उपपदार्थस्य सोमस्यापि साधनत्वेनैव अन्वयो भवतु, एकेनैव रूपेण अन्वयो भवतु। तेन च मत्वर्थलक्षणायाः अपेक्षा नास्ति खलु इति पूर्वपक्षिणाम् आशयः। तत्र सिद्धान्तिभिः उच्यते ततः उभयविधाने वाक्यभेदः। यद्यपि मत्वर्थलक्षणा नास्ति, तथापि अपरः दोषः जायमानः अस्ति। सः कः दोषः इत्युक्ते वाक्यभेदः। वाक्यं भिद्यते। विधेः व्यापारः नाना स्यात्। अनेके व्यापाराः विधेः भवन्ति। सोमस्यापि विधानं कर्तव्यं, यागस्यापि विधानं कर्तव्यम्। एवम् उभयविधाने सोमेन भावयेत्, यागेन भावयेत् इति वाक्यभेदप्रसङ्गः। अयं च वाक्यभेदः दोषः। अतः एवम् एतादृशः दोषः भवति इत्यतः मत्वर्थलक्षणा स्वीकर्तव्या इति सिद्धान्तिनाम् आशयः। तर्हि अन्ये के दोषाः भवन्ति इत्युक्ते सोमस्य यागवत् फलभावनाकरणत्वेन प्राधान्यापातश्च। वस्तुतः फलभावनायां करणं किम् इत्युक्ते धात्वर्थः यागः, परन्तु यागवत् अस्माभिः सोमस्यापि साधनत्वेन अन्वयः कृतः, सोमेन यागेन इति। एवं यागः यथा प्रधानः तद्वदेव सोमः अपि प्रधानः इति भवति। अतः फलभावनाकरणत्वं यथा यागस्य वर्तते, तद्वदेव सोमस्यापि फलभावनाकरणत्वम् अस्माभिः सम्प्रति कल्पितम् इत्यतः यागवत् प्राधान्यं सोमस्यापि भवति। वस्तुतः यागः एव प्रधानः, सोमः अङ्गं, गुणः, परन्तु एवम् अन्वयकरणे यागवत् सोमस्यापि प्राधान्यं स्यात् इति अपरः दोषः। यागार्थत्वानुपपत्तिश्च। वस्तुतः सोमः यागार्थः, सोमः हूयमान् हविः, यागे द्रव्यं भवति सोमः। एवं सोमेन यागस्य निष्पत्तिर्भवति। एवं यागार्थत्वं सोमस्य वक्तव्यं, परन्तु इदानीम् अस्माभिः फलार्थत्वम् अस्माभिः उक्तम्। अतः यागार्थत्वानुपपत्तिः इति कश्चन दोषः। यागे द्रव्यानुपपत्तिश्च। यागे
द्रव्यं नोपपद्यते, न लभ्यते। यतः फलं प्रत्येव सोमस्य करणत्वं, यथा यागस्य फलं प्रति करणत्वं तद्वदेव सोमस्यापि करणत्वम् अस्माभिः कल्पितम् इत्यतः यागे द्रव्यस्य अभावप्रसङ्गः इति अपरः दोषः। अन्यः अपि प्रधानः दोषः जायमानः अस्ति। प्रत्ययवाच्य भावनायाः समानपदोपात्तेन यागेन करणाकाङ्क्षा निवृत्तत्वेन भिन्नपदोपात्तस्य सोमस्य करणत्वेन अन्वयानुपपत्तिश्च स्यात् इति अपरः दोषः। सोमेन यजेत इत्यत्र यजेत इति समानं पदम्, अर्थात् एकं पदं। प्रत्ययस्य अर्थः भवति भावना, अर्थात् शब्दभावना। शब्दभावना विधानं करोति। तेनैव यजेत इति पदेन धात्वर्थः यागः अपि उपात्तः अस्ति। तदेव उक्तं समानपदोपात्तेन यागेन इति। भावनाबोधकपदेन यागोपि उपात्तः, यागोपि बोधितः इत्यतः समानपदश्रुत्या करणाकाङ्क्षा निवृत्तत्वेन धात्वर्थस्य यागस्यैव करणाकाङ्क्षायाम् अन्वयः कर्तव्यः। यतः तत्र समानपदश्रुतिः प्रमाणमस्ति। अतः धात्वर्थस्य यागस्य अन्वये सति करणाकाङ्क्षा निवृत्ता अस्ति। करणाकाङ्क्षा निवृत्तत्वेन भिन्नपदोपात्तस्य सोमस्य, सोमपदं समानपदं न भवति, अपि तु भिन्नं पदं भवति, अतिरिक्तं पदं भवति। तादृश अतिरिक्तपदेन बोधितस्य सोमस्य करणत्वेन अन्वयानुपपत्तिश्च, करणत्वेन अन्वयः न सम्भवति इति अपरः दोषः। एवञ्च सोमेन यागेन इति अन्वये क्रियमाणे पञ्चदोषाः सम्भवन्ति। अतः दोषाणां निवारणार्थं सोमस्य यागस्य च वैशिष्ट्यं सम्पादनीयम्। एवं सोमवैशिष्ट्यं यागे सम्पादनार्थं मत्वर्थलक्षणामपि अभ्युपगम्य अन्वयः कर्तव्यः। सोमवता यागेन इष्टं भावेत् इत्येव वाक्यार्थो भवति। विधिवाक्य अज्ञातार्थ का विधान करेगा, अप्राप्तार्थ का विधान करेगा। जो भी अंश अज्ञात है उसका विधान करेगा। जिस विधि वाक्य में कर्म की प्राप्ति हो गई है उस संदर्भ में सिर्फ गुण का विधान करेगा। इसके लिए उदाहरण है तद्ना जुहुयात। तत्प्रत्यय का अर्थ भावना है। भावना अर्थात शाब्दी भावना विधान करेगा। यह धात्वर्थ हवन अग्निहोत्रम जुहुयात वाक्य से प्राप्त है, इसलिए अग्निहोत्र हवन का विधान नहीं करेगा, अपितु दही का विधान करेगा। दध्ना जुहुयात इत्यत्र होमस्य अग्निहोत्रम जुहुयात इत्यनेन प्राप्तत्वात् होमोद्देशेन दधि मात्र विधानम। यहाँ कर्म माने हवन है। हवन अग्निहोत्रम जुहुयात वाक्य से प्राप्त है, इसलिए विधिवाक्य दही का विधान करता है। दही तो अप्राप्त है, इसलिए दही का विधान करेगा। दध्ना होमम भावयेत। दही साधन है, अप्राप्त है। होम प्राप्त है, इसलिए साध्य है। इसलिए दध्ना होमम भावयेत यह शब्दबोध है। यत्र तो उभयम अप्राप्तम तत्र विशिष्टम विधत्ते। जहाँ कर्म की भी प्राप्ति नहीं है और गुण की भी प्राप्ति नहीं है, वहाँ उन दोनों का विधान करेगा। तदुक्तम नचेदन्येन शिष्टाः। दूसरा प्रमाण से उपदिष्ट नहीं है तो उसका विधान करेगा। इसके लिए उदाहरण है सोमेन यजेत। तत्प्रत्यय का अर्थ है शब्द भावना। यहाँ दो पदार्थ है, सोम है और याग है। ये दोनों अप्राप्त है, इसलिए इन दोनों का विधान सोमेन यजेत वाक्य कर रहा है। इसलिए ये विशिष्ट विधि है।
सोम विशिष्ट याग का विधान इस वाक्य से हो रहा है, इसलिए सोम विशिष्ट याग विधानम ऐसे कहा गया है। इस विधि को विशिष्ट विधि कहते हैं। इस विधि का शाब्द बोध है सोम विशिष्ट याग से इष्ट पावो, इष्ट मिलता है, ऐसा। सोमवान याग ऐसे सोम वैशिष्ट याग में है। तृतीय विभक्ति में सोमवता यागेन इष्टम भावेत, ऐसा शाब्द बोध है। यहाँ इस वाक्य से सोम का भी विधान हो रहा है, याग का भी विधान हो रहा है, फिर भी वाक्य भेद ऐसा दोष नहीं, क्योंकि दोनों को पृथक पृथक रूप से विधान नहीं हो रहा है। सोम का विधान अलग से, याग का विधान अलग से, ऐसा नहीं किया जा रहा है। सोम विशिष्ट याग विधानम, सोम विशिष्ट याग का ये विधान कर रहे हैं। विशिष्ट एक ही पदार्थ रहता है, अलग अलग नहीं है, इसलिए यहाँ वाक्य भेद दोष नहीं है। विशिष्ट विधान करने के लिए मत्वर्थ लक्षणा चाहिए। सोम पदेन मत्वर्थः लक्ष्यते, सोम पद में मत्वर्थ लक्षणा लेने से सोमवता ऐसे वाक्यार्थ बोध हो जाएगा। मत्वर्थ लक्षणा लेके सोमवता ऐसे रूप बनेगा। नहीं मत्वर्थ लक्षणाम विना सोमस्य अन्वयः संभवति, मत्वर्थ लक्षणा छोड़ के सोम का अन्वय याग के साथ नहीं होगा, इसलिए लक्षणा लेना ही पड़ेगा। यदि तावत् सोमयागयोः ऐकरूपेण भावनायां करणत्वेन अन्वयः सोमेन यागेन इष्टं भावेत् इति ततः उभयविधाने वाक्यभेदः। यदि लक्षणा नहीं लेंगे तब सोम का अन्वय कैसे होगा? एक प्रकार है सामानाधिकरण रूप से अन्वय करना, अर्थात एक ही विभक्ति से अन्वय करना। सोमेन यागेन इष्टम भावेत ऐसा अन्वय करना। सोमेन यागेन इष्टम भावेत इस वाक्य से सोम का भी विधान हो रहा है, याग का भी विधान हो रहा है, इसलिए विधेय अनेकत्व प्रयुक्त वाक्य भेद, विधेय अनेक हो गया, इसलिए वाक्य भेद दोष बन रहा है। सोमस्य यागवत फलभावना करणत्वेन प्राधान्यापातः, भावना में करण है, याग है, इसलिए याग प्रधान है। लेकिन याग जैसा ही अन्वय किए हैं, इसलिए सोम भी प्रधान हो रहा है। जैसे याग प्रधान है फल भावना में, वैसे ही सोम भी प्रधान बन रहा है। यागार्थत्वानुपपत्ति ही, सोम याग के लिए, लेकिन हम फल के लिए ऐसा कह रहे हैं, इसलिए सोमेन यागेन इष्टम भावेत ऐसे अन्वय करने से याग के लिए द्रव्य नहीं मिलता। यागे द्रव्यानुपपत्ति ही, याग का अनुष्ठान के लिए द्रव्य नहीं है, क्योंकि सोम फल के लिए है, इसलिए याग के लिए द्रव्य नहीं मिलता है। प्रत्ययवाच्य फल भावनायाम, प्रत्यय का अर्थ है भावना, एक ही पद से याग भी आ रहा है और भावना रूप अर्थ भी आ रहा है, इसलिए एक ही पद से दो अर्थ आ रहा है, इसलिए समान पदश्रुति कहते हैं। इस समान पदश्रुति प्रमाण से याग का अन्वय करण रूप से करेंगे, सोम का अन्वय नहीं करेंगे। क्यों? क्योंकि वो भिन्न पदार्थ है, समान पद नहीं, अतिरिक्त पद है, इसलिए अतिरिक्त पद का जो अर्थ है सोम, उसका अन्वय करण रूप में नहीं करेंगे, क्योंकि वाक्य प्रमाण से अन्वय होगा। सोम का अन्वय जब भावना में करेंगे तब वाक्य प्रमाण बन जाएगा, याग का अन्वय जब करेंगे तब एक पद श्रुति प्रमाण रहता है। यागेन करणाकांक्षा निवृत्तत्वेन, भावना में 3 आकांक्षा है, उसमें एक आकांक्षा है करणाकांक्षा। करणाकांक्षा में याग का अन्वय करते हैं, इसलिए करणाकांक्षा निवृत्त हो जाती है। इसलिए भिन्न पदोपात्तस्य सोमस्य कर्णत्वेन अन्वयानुपपत्ति ही, भिन्न पदार्थ
अर्थात उपपदार्थ जो सोम है, सोम का अन्वय फिर करण रूप से नहीं बनेगा, क्योंकि याग का अन्वय हो गया है। सर्वेभ्यः धन्यवादाः।